श्रीकृष्णस्तोत्रम्। इन्द्र उवाच। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवाय नानारूपधरं वरं शुक्लरक्तपीतश्यामं योगानुकर्मणेन च शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्म तेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया साद्रं वृन्दारणे च कुत्रचित् कुत्रचिन्निर्जने राधा वक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कवरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं राधाचर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया साध्रं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा प्रणेवत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा तेन चाङ्गगिरिसे दत्तं गुरुवेङ्गगिरिसां मुने इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवं जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः नहि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवाय नानारूपधरं वरं शुक्लरक्तपीतश्यामं योगानुकर्मणेन च शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्म तेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया साद्रं वृन्दारणे च कुत्रचित् कुत्रचिन्निर्जने राधा वक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कवरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं। राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा रणे वत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा तेन चाङ्गगिरिसे दत्तं गुरुवेङ्गगिरिसां मुने इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवं जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः नहि पश्यति स्वप्नेऽपि यमदूतं यमालयम् अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवाय नानारूपधरं वरं शुक्लरक्तपीतश्यामं योगानुकर्मणेन च शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारणे च कुत्रचित् कुत्रचिन्निर्जने रण्ये राधा वक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कवरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा रणे वत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा तेन चाङ्गगिरिसे दत्तं। गुरु वेङ्गगिरिसामुने। इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत्। इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवम्। जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः। नहि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं। गुणातीतं निराकारं स्वेच्छामयमनन्तकं। भक्तध्यानाय सेवाय नानारूपधरं वरं। शुक्लरक्तपीतश्यामं योगानुकर्मणेन च। शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं। त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्म तेजसा। द्वापरे पीतवर्णं च शोभितं पीतवाससा। कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं। नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं। नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं। गोपिकाचेतनहरं राधाप्राणाधिकं परं। विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च। रूपेण प्रतिमेनैव रत्नभूषणभूषितं। कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं। क्रीडन्तं राधया साद्रं वृन्दारणे च कुत्रचित्। कुत्रचिन्निर्जने रण्ये राधा वक्षस्थलस्थितं। जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित्। राधिका कबरीभारं कुर्वन्तं कुत्रचिद्वने। कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं। राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा। पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा। दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित्। कुत्रचिद्राधया साध्रं गच्छन्तं रासमण्डलं। राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित्। सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित्। राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित्। विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित्। भुक्तवन्तं तालफलं बालकैः सह कुत्रचित्। वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा। गवाङ्गणं व्याहरन्तं कुत्रचिद्रालकः सह। कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित्। विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा। गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह। स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया। पुरा दत्तेन गुरुणा रणे वत्रासुरेण च। कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते। एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं। दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा। तेन चाङ्गगिरिसे दत्तं गुरु वेङ्गगिरिसामुने। इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत्। इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवम्। जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः। नहि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं। गुणातीतं निराकारं स्वेच्छामयमनन्तकं। भक्तध्यानाय सेवाय नानारूपधरं वरं। शुक्लरक्तपीतश्यामं योगानुकर्मणेन च। शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं। त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्म तेजसा। द्वापरे पीतवर्णं च शोभितं पीतवाससा। कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं। नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं। नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं। गोपिकाचेतनहरं राधाप्राणाधिकं परं। विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च। रूपेण प्रतिमेनैव रत्नभूषणभूषितं। कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं। क्रीडन्तं राधया साद्रं वृन्दारणे च कुत्रचित्। कुत्रचिन्निर्जने रण्ये। राधा वक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कबरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा रणे वत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते। एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा तेन चाङ्गगिरिसे दत्तं गुरुवेङ्गगिरिसां मुने। इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवं। जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवाय नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुकर्मणेन च शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारणे च कुत्रचित् कुत्रचिन्निर्जने रण्ये राधा वक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कबरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा रणे वत्रासुरेण च। कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते। एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा। तेन चाङ्गगिरिसे दत्तं गुरुवेङ्गगिरिसां मुने। इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत्। इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवम्। जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः। न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं। भक्तध्यानाय सेवाय नानारूपधरं वरं शुक्लरक्तपीतश्यामं योगानुकर्मणेन च शुक्लतेजस्वरूपं च सत्ये सत्ये स्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा। द्वापरे पीतवर्णं च शोभितं पीतवाससा। कृष्णवर्णं कलो कृष्णं परिपूर्णतं प्रभुं नवधाराधरोकृष्ट श्यामसुन्दरविग्रहं। नन्दकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं। विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं। कन्दर्पकोटिसौन्दर्यं बिभ्रन्तं शान्तमीश्वरं क्रीडन्तं राधया साद्रं वृन्दारणे च कुत्रचित् कुत्रचिन्निर्जने रण्ये राधा वक्षस्थलस्थितं। जलक्रीडां प्रकुर्वन्तं राधिका सहितः क्वचित् राधिका कबरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिका पादे दन्तवन्तं लक्तकं। राधा चर्वितताम्बूलं ग्रहन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्ति वक्रचक्षुषा। दन्तवन्तं च राधाये कृत्वा मालां च कुत्रचित् कुत्रचिद्राधया साध्रं गच्छन्तं रासमण्डलं। राधा दत्तां गले मालां धृत्वन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विरहन्तं च कुत्रचित्। राधां गृहीत्वा गच्छन्तं विहाय तां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित्। भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा। गवां गणं व्याहरन्तं कुत्रचिद्रालकः सह कालीयमूर्धनि पादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा। गायन्तं रम्यसङ्गीतं कुत्रचिद्रालकः सह स्तुत्वा शक्रः स्तवेन्द्रेण प्रणनाम हरिं भिया। पुरा दत्तेन गुरुणा रणे वत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते। एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत् कुमाराय पुष्करे ब्रह्मणा पुरा। तेन चाङ्गगिरिसे दत्तं गुरुवेङ्गगिरिसां मुने। इदमिन्द्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत्। इह प्राप्य दृढां भक्ति मन्ते दास्यं लभे ध्रुवम्। जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः। न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम्। इति श्री ब्रह्मवैवर्ते इन्द्रकृतं श्रीकृष्णस्तोत्रं सम्पूर्णम्। ॐ श्रीकृष्णार्पणमस्तु।